प्रातः स्मरामि रघुनाथ मुखारविन्दम् लम्बालकावलि मधुव्रत मुग्धसोवम् मन्दस्मितांशुमानीय मरालसोहम् कारुण्यपूरित कटाक्ष कृतार्थ रक्षम् प्रातः शृणोमि रघुनायक वाक्य जालम् दीनौघ रक्षण महा व्रत लब्ध मूलम् श्रोष्यामि येन कथं चन कालदूत वक्त्रोद्गतं जहि विदारय ताडयेति प्रातर्भजामि रघुनायक वामहस्तम् कूदण्ड दण्ड परिमण्डितमद्भुताभम् यद्दर्शनाद् हृदयमासर पुङ्गमाना सद्यत् स्फुरत्यखिल लोक जयोद्धताराम् प्रातश्रयामि रघुनायक दक्ष हस्तम् साधुद्रुहां विदलनोत्सुकमानयुक्तम् आर्ताभयानपण महाव्रतबद्धदीक्षम् दीनाल्यभीष्टवरदान सुधासनद्रुम् प्रातर्नमामि रघुनाथपदारविन्दम् देवासुरोरगमुनीन्द्रमनुष्यवन्द्यम् यस्पर्शभाग्यवसतो भरतप्रियार्थम् साम्राज्यमापकिल दारुत पादुकाख्यम् साम्राज्यमापकिल दारुत पादुकाख्यम् इति श्री अगस्त्य मुनिकृतम् श्रीराम प्रातस्मरणम् सम्पूर्णम्।